అష్టక స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి జిగదాదిమనాదిరదం పరతుల్యతను ధృతకంజరథంగ ప్రణమామి రమాధిపతి तमहं प्रणमामिरमाधिपतिं तमहं कमलाननकञ्जरतं विरतं हृदियोगिजनैः कलितं ललितं कुजनैः सुजनैः अलभं सुलभम् प्रणमामिरमाधिपतिं तमहं प्रणमामिरमाधिपतिं तमहं <coughs> मुनिवृन्दहृदिस्तपदं सुपदं निखिलाध्वरभागभुजं सुभुजं ऋतवासवमुख्यमदं विमदम् णमामि रमाधिपतिं तमहम् प्रणमामि रमाधिपतिं तमहम् <coughs> <coughs> हृतदानवदृक्तबलं सुबलं स्वचनास्त समस्तमलं विमलं समपास्त सुधरं प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमहम् <coughs> परिकल्पित सर्वकलं विकलं सकलागमगीतगुणं विगुणं भवपाशनिराकरणं शरणम् प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमहं मृतिजन्मजराशमनं कमलं शरणागतभीतिहरं दहरं परितुष्टरमाहृदयं सुदयम् प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमहं सकलावनिबिम्बधरं स्वधरं परिपूरित सर्वदिशं सुदृशम् गतशोकमसोकरं सुकरं प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमः मथितार्णवराजरसं सरसं ग्रथिताखिललोकहृदं सुहृदं प्रथिताद्भुतशक्तिगणं सुगुणं प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमहं प्रणमामि रमाधिपतिं तमहम् सुखराशिकरं भवपन्तहरं परमेष्टकमेतदनन्यमतिः पठतीह तु योऽशमेव नरो लभते खलु विष्णुपदं सपरं। लभते खलु विष्णुपदं